ओम अथ वैदिक ब्राह्मणानां कृते भोजनारंभे त्रिसुवर्ण मंत्राणां पाठः। ओम ब्रह्ममेतु मां मधुमेतु मां ब्रह्ममेव मधुमेतु मां यास्ते सोम प्रजावत्सोभिषो अहं दुष्स्वप्नहं दुर्श्वः यास्ते सोम प्राणागुंस्ताञ्जुहोमि त्रिसुवर्णमयाजितं ब्राह्मणाय दद्यात् ब्रह्महत्यां वा एते घ्नन्ति ये ब्राह्मणास्त्रिसुवर्णं पठन्ति ते सोमं प्राप्नुवन्ति आसहस्रात् पंक्तिं पुनन्ति। ॐ ब्रह्ममेधया मधुमेधया ब्रह्ममेव मधुमेधया अद्यानो देवसवितः प्रजावत्सावी सौभगं परादुष्वप्नियगुंसुवा विश्वानि देवसवितर्दुरितानि परासुवा जद्भद्रं दन्न आसुवा मधुब्बातारितायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्त्वौषधीः मधुनक्तमुतोषसि मधुमत्पार्थिवगुंरजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुं अस्तु सूर्याः माध्वीर्गावो भवन्तु नः। य इमं त्रिसुवर्णमयाजितं ब्राह्मणाय दद्यात् भ्रूणहत्यां वा एते घ्नन्ति ये ब्राह्मणास्त्रिसुवर्णं पठन्ति ते सोमं प्राप्नुवन्ति आसहस्रात् पंक्तिं पुनन्ति। ॐ ब्रह्ममेधवा मधुमेधवा ब्रह्ममेव मधुमेधवा ब्रह्मादेवानां पदवी कवीना मृषिर्विप्राणां महिषो मृगाणां श्येनो गृध्राणागुं स्वधितिर्बनानागुं सोमः पवित्रमत्येतिरेवन्ना हग्गुंसाः शुचिषद्वसुरन्तरिक्षसद्धोता वेदिषदतिथिर्दुरोणसद् नृषद्वरसद्रितसद्व्योमसदब्जा गोजारितजा अद्रिजारितं बृहत् ऋचेत्वा रुचेत्वा समिथ्यश्रवन्ति सरितो नधेनाः अन्तर्हृदा मनसा पूयमानाः घृतस्य धारा अभिचाकशीमि हिरण्ययो वेदसो मध्य आदाम् तस्मिन् सुवर्णो मधुमत्कुलायि भजन्नास्ते मधुदेवताभ्यः तस्यासदे हरयः सप्ततीरे स्वधान्दुहाना अमृतस्य धाराम् य इदं त्रिसुवर्णमयाजितं ब्राह्मणाय दद्यात् वीरहत्यां वा एते घ्नन्ति ये ब्राह्मणास्त्रिसुवर्णं पठन्ति ते सोमं प्राप्नुवन्ति आसहस्रात् पंक्तिं पुनन्ति। ॐ शान्तिः शान्तिः शान्तिः।